ॐ नमामि धूतं रामस्य सुकथं च सुरथं वेनं वृत्तमहाबाहुं सर्वशत्रुनिवारणं नानारत्नसमायुक्तं कुण्डलादिविराजितं सर्वधाभेश्च धातारं सतां वै दृढमाहवे वासिनं चक्रधीतस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोनितरङ्गस्य भातेन परिशोभिते नानाहं देशगतैः षट्मिः सेव्यमाना नृपोत्तमैः धूपधीपादिनैवेद्यैः पञ्चकातेषु शक्तिता भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभम् व्यासतीर्थ यतीन्द्रेण पूजितं च पितारतः त्रिवारं यः पठे नित्यं भक्त्या त्विजोत्तमान् सर्वं वाञ्छितं लभते षण्म साभ्यन्तरे खलु पुत्रार्ते लभते पुत्रं यशोर्ते लभते यशः विद्यार्ते लभते विद्या धनार्ते लभते धनं सर्वदा मासु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहा स याति नरकध्रुवम् इति श्रीव्यासराजयति कृत यन्त्रोत्तारक हनुमत् स्तोत्रम् ॐ शब्दराजाय विद्महे वायुपुत्राय धीमहि Oh.
ज्ञानरूपम् एतत् प्रज्ञातं नमाबहुमतं जन्म जन्मान्तरेपि तत्पादपोरुहा युगगताः निश्चला भक्तिरस्तु दिविवां भुविवां ममस्तमासं नरकैर्भारकान्दकप्रगमम्